ஹாய். பகவான் பரமேஸ்வரன் உமாதேவியாருக்கு இராமாயணத்தினுடைய மகிமைகளை பெருமைகளை எடுத்து சொல்லும் பொழுது பலவிதமான பாராயண முறைகளையும் சொல்லியிருக்கார். இந்த பாராயண முறைகளெல்லாம் உமா சம்ஹிதை என்ற அந்த நூலில் குறிப்பிடப்பட்டுள்ளவை. ஜாதக ரீதியாக ஒருவருக்கு என்ன தசாபுக்திகள் நடக்கிறதோ அந்த மாதிரி ஒரு தசாபுக்திக்கும் என்ன விதமான பாராயணம் செய்ய வேண்டும் அப்படின்றதையும் சொல்லியிருக்கார். இந்த பாராயண முறைகள் ஒருத்தருக்கு ஜாதக ரீதியாக தசாபுக்தி சரியில்லைன்னும் பொழுது பரிகாரமாகவும் அமையும். தசாபுக்தி நல்லது செய்யும்பொழுது இது நன்மையை மேலும் கூட்டி தருவதாக அமையும். இந்த உமா சம்ஹிதையில் குறிப்பிடப்பட்டிருக்கிற பாராயண முறைகள், பூஜை முறைகள், நிவேதனங்கள் அது முடிந்தவர்கள் செய்யலாம், பாராயணம் செய்யலாம். முடியாதவர்கள் இது கேட்குறதே ஒரு பாராயணமாக செய்யலாம். குரு தசைக்கு குறிப்பிடப்பட்டிருக்கிற பாராயணம் சுந்தரகாண்டத்தினுடைய முதல் சர்க்கம், அது இங்கே கொடுத்துருக்கோம். பாராயணத்தில் முக்கியமாக தியான ஸ்லோகங்கள், பாராயணத்துக்கு முந்தினையும் அதுக்கப்புறம் பாராயணத்தினுடைய முடிவிலையும் சொல்லப்பட வேண்டிய ஸ்லோகங்கள், இது பொதுவாக 3 பிரிவுகளாக இருக்குது. ஸ்மார்த்தர்களுக்கு, வைஷ்ணவர்களுக்கு, மாத்வரர்களுக்கு அப்படின்னு. அதாவது சைவர்கள், வைஷ்ணவர்கள், மாத்வர்கள் எப்படி. இங்கே நாம் கொடுத்துருக்கிறது ஸ்மார்த்த முறையிலான தியான ஸ்லோகங்கள். வைஷ்ணவர்களோ மாத்வர்களோ தங்களுக்கு உண்டான தியான ஸ்லோகங்களை சொல்லிக்கொள்ளலாம். Hope this video is useful. கஜானன நமஸ்கிருத்ய शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्राद्या पारिषद्या परशतं विघ्नन्निघ्नं तिशततं विश्वक्षेणं तमाश्रये. वागीशाद्या सुमनसः सर्वार्थानाम् उपक्रमे यन्नत्वा कृतकृत्यास्युस्तं नमामि गजाननं. श्रीगुरुभ्यो नमः. सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्. सरस्वती प्रार्थना. दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयीम् अक्षमालां ददाना हस्ते नैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना. वाल्मीकि प्रार्थना. कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं. वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति परां गतिं. यः पिबन्न सततं रामचरितामृतसागरम् अतृप्तः तं मुनिं वन्दे प्राचेदसमकल्मषम्. हनुमन्नमस्क्रिया. गोष्पदीकृतवाराशिम् अशकीकृतराक्षसं रामायणमहामालारत्नं वन्दे अनिलात्मजं. अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्. उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्. आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं. यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्. मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि. श्रीरामायण प्रार्थना. ह्यकन्नाञ्जलि संपुटैरह रहः सम्यक् पिबद्यादराद् वाल्मीकेर्वदनारविन्दगलितं रामायणाख्यं मधु जन्मव्याधिजरा विपत्तिमरणैरत्यन्तसोपद्रवं संसारं सविहाय गच्छति पुमान् विष्णोः पदं शाश्वतं. तदुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरश्च वदं निशामयध्वम्. वाल्मीकिगिरिसम्भूता रामसागरगामिनी पुनातु भुवनं पुण्या रामायणमहानदी. श्लोकसारसमाकीर्णं सर्गकल्लोलसङ्कुलं काण्डग्राहमहामीनं वन्दे रामायणार्णवम्. वेदवेद्ये परे पुंसि जाते दशरथात्मजे
वेदप्राचेतसादासीत् साक्षात् रामायणात्मना। श्रीरामध्यानक्रमः वैदेही सहितं सुरुद्रमदले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामळम्। वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्राश्रुतः शत्रुघ्नो भरतश्च पार्श्वदलयोः वायुवादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामळम्। नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीमद् रामायणத்தினுடைய முதல் ஸ்லோகம். तपस्वाध्याय निरतं तपस्वी वाग्विदां वरं नारदं परिपपृच्छ वाल्मीकिर्मुनिपुङ्गवम्. श्रीमद् सुन्दरकाण्डं முதல் सर्गम्. ततो रावणनीतायाः सीतायाः शत्रुकर्षणः येष पदमन्वेष्टुं चारणाचरिते पति दुष्करं निष्प्रतिद्वन्द्वं चिकीर्षन् कर्मवानरः समुदग्रशिरो ग्रीवो गवां पतिरिवा बभौ अथ वैडूर्यवर्णेषु शाद्वलेषु महाबलः धीरः सलिलकल्पेषु विचचारयता सुखं द्विजान् वित्रासयन् धीमानुरसा पादपान् हरन् मृगांश्च सुबहून् निघ्नन् प्रवृद्ध इव केसरी नीललोहितमाञ्जिष्टपत्रवर्णैः सितासितैः स्वभावविहितैश्चित्रैर्धातुभिः समलङ्कृतं कामरूपिभिराविष्टमभीक्ष्णं सपरिच्छदैः यक्षकिन्नरगन्धर्वैर्देवकल्पैश्च पन्नगैः। स तस्य गिरिवर्यस्य तले नागवरायुते तिष्ठन् कपिवरस्तत्र हृदे नाग इवा बभौ। स सूर्याय महेन्द्राय पवनाय स्वयंभुवे भूतेभ्यश्चाञ्जलिं कृत्वा चकार गमने मतिम्। अञ्जलिं प्राङ्मुखः कृत्वा पवनायात्मयो नये ततो हि ववृधे गन्तुं दक्षिणो दक्षिणां दिशं प्लवङ्गप्रवरैर्धृष्टः प्लवने कृतनिश्चयः ववृधे रामवृद्ध्यर्थं समुद्र इव पर्वसु निष्प्रमाणशरीरः सन् लिलङ्गयिषुरर्णवं बाहुभ्यां पीडयामास चरणाभ्यां च पर्वतं स च चालाचलाश्चापि मुहूर्तं कपिपीडितः तरूणां पुष्पिताग्राणां सर्वं पुष्पमशातयत् तेन पादपमुक्तेन पुष्पौघेन सुगन्धिना सर्वतः संवृतः शैलो बभौ पुष्पमयो यथा तेन वोत्तमवीर्येण पीड्यमानः स पर्वतः सलिलं सम्प्रसुस्रावमदं मत्त इव द्विपः पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः रीतिर्निर्वर्तयामास काञ्चनां जनराजतीः मुमोच च शिलाः शैलो विशालाः समनशिलाः मध्यमेनार्चिषा जुष्टो धूमराजीरिवानलः गिरिणा पीड्यमानेन पीड्यमानानि सर्वतः गुहाविष्टानि भूतानि विने दुर्विकृतैश्वरैः स महान् सत्त्वसन्नादशैलपीडानिमित्तजः पृथिवीं पूरयामास दिशश्चोपवनानि च शिरोभिः पृथिभिः सर्पाव्यक्तस्वस्तिकलक्षणैः वमन्तः पावकं घोरं ददंशुर्दशनैः शिलाः तास्तदा सविषैर्धष्टाः कुपितैस्तैर्महाशिलाः जज्वलुः पावकोद्दीप्ता बिभिदुश्च सहस्रधा यानि चौषधजालानि तस्मिन् जातानि पर्वते विषग्नान्यपि नागानां न शेकुशमितं विषं विद्यतेयं गिरिर्भूतैरिति मत्वा तपस्विनः त्रस्ता विद्याधरस्तस्मादुत्पेतुः स्त्रीगणैः सह पानभूमिगतं हित्वा हैममासवभाजनं पात्राणि च महार्हाणि करकांश्च हिरण्मयान् लेह्यानुच्चावचान् भक्ष्यान् मांसानि विविधानि च आर्षभाणि च चर्माणि खड्गांश्च कनकत्सरून्
कृतकण्ठगुणाः क्षीबा रक्तमाल्यानुलेपनाः रक्ताक्षाः पुष्कराक्षाश्च गगनं प्रतिपेदिरे हारनूपुरकेयूरपारिहार्यादराः स्त्रियः विस्मिताः सस्मितास्तस्तुराकाशे रमणैः सह दर्शयन्तो महाविद्यां विद्यधरमहर्षयः सहितास्तस्तुराकाशे वीक्षां चक्रुश्च पर्वतं शुश्रुवुश्च तदा शब्दं ऋषीणां भावितात्मनां चारणानां च सिद्धानां स्थितानां विमलेऽम्बरे एष पर्वतसंकाशो हनुमान् मारुतात्मजः तितिर्षति महावेगः समुद्रं मकरालयं रामार्तं वानरार्तं च चिकीर्षन् कर्मदुष्करं समुद्रस्य परं पारं दुष्प्रापं प्राप्तुमिच्छति इति विद्याधरः श्रुत्वा वाचस्तेषां महात्मनां तमप्रमेयं ददृशुः पर्वते वानरर्षभं दुदुवे च स रोमाणि चकम्पे चाचलोपमः ननादसुमहानादं सुमहानिवतो यदः आनुपूर्व्येण वृत्तं च लाङ्गूलं रोमभिश्चितम् उत्पतिष्यन् विचिक्षेप पक्षिराज इवोरगं तस्य लाङ्गूलमाविद्धमात्तवेगस्य पृष्ठतः ददृशे गरुडेनेव ह्रीयमाणो महोरगः बाहू संस्तम्भयामास महापरिगसन्निभौ ससाद च कपिकट्या चरणौ संचुकोच च संहृत्य च भुजौ श्रीमां तथैव च शिरोधरां तेजस्सत्त्वं तथा वीर्यमाविवेश स वीर्यवान् मार्गमालोकयन् दूरादूर्ध्वं प्रणिहिते क्षणः रुरोधहृदये प्राणानाकाशमवलोकयन् पद्भ्यां दृढमवस्थानां कृत्वा स कपिकुञ्जरः निकुञ्च्य कर्णौ हनुमान् उत्पतिष्यन्महाबलः वानरान् वानरश्रेष्ठ इदं वचनमब्रवीत् यथा राघवनिर्मुक्तः शरश्वसनविक्रमः गच्छेत् तद्वद्गमिष्यामि लङ्कां रावणपालिताम् न हि द्रक्ष्यामि यदि तां लङ्कायां जनकात्मजाम् अनेनैव हि वेगेन गमिष्यामि सुरालयम् यदि वा त्रिदिवे सीतां न द्रक्ष्यामि कृतश्रमः बद्ध्वा राक्षसराजानमानयिष्यामि रावणं सर्वदा कृतकार्योऽहमेष्यामि सह सीतया आनयिष्यामि वा लङ्कां समुत्पाट्य स रावणाम् एवमुक्त्वा तु हनुमान् वानरान् वानरोत्तमः उत्पपातात वेगेन वेगवान् अविचारयन् सुपर्णमिव चात्मानं मेने स कपिकुञ्जरः समुत्पतति तस्मिंस्तु वेगोत्तेन गरोहिणः संहृत्य विटपान् सर्वान् समुत्पेतुः समन्ततः समत्तको यष्टिमकान् पादपान् पुष्पशालिनः उद्वहन्नूरुवेगेन जगाम विमलेऽम्बरे ऊरुवेगोत्तदा वृक्षा मुहूर्तं कपिमन्वयुः प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः तमूर्वेगोन्मथिताः सालाश्चान्येन गोत्तमाः अनुजग्मुर्हनुमन्तं सैन्या इव महीपतिम् सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः हनुमान् पर्वताकारो बभूवद्भुतदर्शनः सारवन्तोत ये वृक्षान्यमज्जन् लवणाम्भसि भयादिव महेन्द्रस्य पर्वतावरुणालये स नानाकुसुमैः कीर्णः कपिः साङ्कुरकोरकैः शुशुभे मेघसंकाशः खद्योतैरिव पर्वतः विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः अवशीर्यन्त सलिले निवृत्ताः सुहृदो यथा लघुत्वेनोपपन्नं तद्विचित्रं सागरे पतत् द्रुमाणां विविधं पुष्पं कपिवायुसमीरितं ताराचितमिवाकाशं प्रबभौ च महार्णवः पुष्पौघेनानुबद्धेन नानावर्णेन वानरः
बभौ मेघ इवाकाशे विद्युद्गणविभूषितः तस्य वेगसमाधूतैः पुष्पैस्तोयमदृश्यत ताराभिरभिरामाभिरुदिताभिरिवाम्बरं तस्याम्बरगतौ बाहू ददृशा ते प्रसारितौ पर्वताग्राद्विनिष्क्रान्तौ पञ्चास्याविव पन्नगौ पिबन्निव बभौ श्रीमान् सोर्मिजालं महार्णवं पिपासुरिव चाकाशं ददृशे स महाकपिः तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणः नयने विप्रकाशेत पर्वतस्ताविवानलौ पिङ्गे पिङ्गाक्षमुख्यस्य बृहती परिमण्डले चक्षुषी सम्प्रकाशेते चन्द्रसूर्याविबोधितौ मुखं नासिकया तस्य ताम्रया ताम्रमा बभौ सन्ध्यया समभिस्पृष्टं यथा तत्सूर्यमण्डलं लाङ्गूलं च समाविद्धं प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितः लाङ्गूलचक्रेण महान् शुक्लदंष्ट्रोऽनिलात्मजः व्यरोचत महाप्राज्ञः परिवेशीव भास्करः स्पिग्देशेनाभिताम्रेण रराजस महाकपिः महता दारितेनेव गैरिकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरं कक्षान्तरगतो वायुजीमूत इव गर्जति केयथा निपतत्युल्का ह्युत्तरान्ताद्विनिसृता दृश्यते सानुबन्धश्च तथा च स कपिकुञ्जरः पतत्पदङ्गसंकाशो व्यायतः शुशुभे कपिः प्रवृद्ध इव मातङ्गः कक्ष्यया भद्यमानया उपरिष्टाच्चरीरेण चायया चावगादया सागरे मारुताविष्टा नौरीवासीत्तदा कपिः यं यं देशं समुद्रस्य जगाम स महाकपिः ससतस्योरुवेगेन सोन्माद इव लक्ष्यते सागरेऽस्योर्मिजालानामुरसा शैलवर्ष्मणाम् अभिघ्नंस्तु महावेगः पुप्लुवे स महाकपिः कपिवातश्च बलवान् मेघवातश्च निःसृतः सागरं भीमनिर्घोषं कम्पयामास तुर्भृशं विकर्षन्नूर्मिजालानि बृहन्ति लवणाम्भसि पुप्लुवे कपिशार्दूलो विकिरन्निव रोदसी मेरुमन्दरसंकाशानुद्धतां समहार्णवे अतिक्रामन्महावेगस्तरङ्गान् गणयन्निव तस्य वेगसमुद्धूतं जलं स जलदं तदा अम्बरस्तं विबभ्राज शारदाभ्रमिवा ततं तिमिनक्र ईशाः कूर्मादृशं ते विवृतास्तदा वस्त्रापकर्षणेनेव शरीराणि शरीरिणां प्लवमानं समीक्ष्यात् भुजङ्गाः सागरालयाः व्योम्नितं कपिशार्दूलं सुपर्ण इति मे तीरे दशयोजनविस्तीर्णा त्रिगुंशद्योजनमायता छाया वानरसिंहस्य जले चारुतराभवत् श्वेताभ्रगनराजीव वायुपुत्रानुगामिनी तस्य सा शुशुभेच्छाया वितता लवणाम्भसि शुशुभे सुमहातेजा महाकायो महाकपिः वायुमार्गे निरालम्बे पक्षवान् इव पर्वतः येनासौ याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृत इवार्णवः आपाते पक्षिसङ्घानां पक्षिराज इव व्रजन् हनुमान्मेघजालानि प्रकर्षन् मारुतो यथा पाण्डुरारुणवर्णानि नीलमाञ्जिष्टकानि च कपिना कृष्यमाणानि महाभ्राणि चकाशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते प्लवमानं तु तं दृष्ट्वा प्लवङ्गं त्वरितं तदा
ववृषुः पुष्पवर्षाणि देवगन्धर्वचारणाः तताप न हितं सूर्यः प्लवन्तं वानरेश्वरम् सिषेवे च तदा वायुरामकार्यार्थं सिद्धये ऋषयस्तुष्टुवुश्चैनं प्लवमानं विहाय सा जगुश्च देवगन्धर्वाः प्रशंसन्तो महौजसः नागाश्च तुष्टुवुर्यक्षा रक्षांसि विबुधाः खगाः प्रेक्ष्याकाशे कपिवरं सहसा विहतक्लमम् तस्मिन् प्लवगशार्दूले प्लवमाने हनूमति इक्ष्वाकुकुलमानार्ति चिन्तयामास सागरः साहाय्यं वानरेन्द्रस्य यदि नाहं हनूमतः करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् अहमिक्ष्वाकुनाथेन सगरेण विवर्धितः इक्ष्वाकु सचिवश्चायं नावसीदितुमर्हति तथा मया विदातव्यं विश्रमेत यथा कपिः शेषञ्च मयि विश्रान्तः सुखेनाधिपतिष्यति इति कृत्वा मतिं साध्वीं समुद्रश्चन्नमम्भसि हिरण्यनाभं मैनाकमुवाच गिरिसत्तमं त्वमिहासुरसङ्घानां पातालतलवासिनां देवराज्ञा गिरिश्रेष्ठपरिगः त्वमेषां जातवीर्याणां पुनरेवोत्पतिष्यतां पातालस्याप्रमेयस्य द्वारमावृत्य तिष्ठसि तिर्यगूर्ध्वमधश्चैव शक्तिस्ते शैलवर्धितुं तस्मात् संचोदयामि त्वामुत्तिष्ठ गिरिसत्तम स एष कपिशार्दूलस्त्वामुपर्येति वीर्यवान् हनुमान् रामकार्यार्थं भीमकर्मार्कमाप्लुतः अस्य साह्यं मया कार्यमिक्ष्वाकुकुलवर्तिनः मम हि इक्ष्वाकवः पूज्याः परं पूज्यतमास्त्व तव कुरु साचिव्यमस्माकं ननः कार्यमतिक्रमेत् कर्तव्यमकृतं कार्यं सतां मन्युमुदीरयेत् सलिलादूर्ध्वमुत्तिष्ठत्तिष्ठत्वेषकपिस्त्वयि अस्माकं मतिथिश्चैव पूज्यश्च प्लवतां वरः चामीकरमहानाभदेवगन्धर्वसेवित हनुमांस्त्वयि विश्रान्तस्ततः शेषं गमिष्यति स एष कपिशार्दूलस्त्वामुपर्येति वीर्यवान् काकुस्तस्यानृशंस्यं च मैथिल्याश्च विवासनं श्रमं च प्लवगेन्द्रस्य समीक्ष्योत्तातुमर्हसि हिरण्यनाभो मैनाको निशम्य लवणाम्बसः उत्पपातजलात्तूर्णं महाद्रुमलतायुतः स सागरजलं भित्त्वा बभूवाभ्युत्थितस्तदा यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः स महात्मा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गाणि सागरेण नियोजितः शातकुम्भमयैः शृङ्गैः स किन्नरमहोरगैः आदित्योदयसंकाशैरालिखर्भिर्वाम्बरं तप्तजाम्बूनदैः शृङ्गैः पर्वतस्य समुक्थितैः आकाशं शस्त्रसंकाशमभवत् काञ्चनप्रभं जातरूपमयैः शृङ्गैः भ्राजमानैः स्वयंप्रभैः आदित्यशतसंकाशः सोऽभवद्गिरिसत्तमः तमुक्तितमसङ्गेन हनुमानग्रतस्थितं मध्ये लवणतो यस्य विघ्नोऽयमिति निश्चितः सतमुच्छ्रितमत्यर्थं महावेगो महाकपिः उरसा पातयामास जीमूतमिव मारुतः स तदा पातितस्तेन कपिना पर्वतोत्तमः बुद्ध्वा तस्य कपेर्वेगं जहर्ष च ननन्द च तमाकाशगतं वीरमाकाशे समुपस्थितः प्रीतो हृष्टमना वाक्यमब्रवीत् पर्वतः कपिं मानुषं धारयन् रूपमात्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तम निपत्य मम शृङ्गेषु विश्रुमस्व यथा सुखं राघवस्य कुले जातैरुदधिः परिवर्धितः स त्वां
रामहिते युक्तं प्रत्यर्चयति सागरः। कृते च प्रतिकर्तव्यमेष धर्मः सनातनः सोऽयं तत् प्रतिकारार्थी त्वत्तः सन्मानमर्हति। त्वं निमित्तमनेनाहं बहुमानान् प्रचोदितः तिष्ठ त्वं कपिशार्दूलमयि विश्रम्य गम्यतां योजनानां शतं चापि कपिरेष समाप्लुतः तव सानुषु विश्रान्तः शेषं प्रक्रमतामिति। तदिदं गन्धवत्स्वादु कन्दमूलफलं बहु तदास्वाद्य हरिश्रेष्ठविश्रान्तो अनुगमिष्यसि। अस्माकमपि सम्बन्धः कपिमुख्यत्वयास्ति वै प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः। वेगवन्तः प्लवन्तो ये प्लवगा मारुतात्मज तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जर। अतिथिः किल पूजार्हः प्राकृतो अपि विजानता धर्मं जिज्ञासमानेन किं पुनस्त्वादृशो महान्। त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जर। पूजिते त्वयि धर्मज्ञ पूजां प्राप्नोति मारुतः तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणं। पूर्वं कृतयुगे तात पर्वताः पक्षिणो भवन् ते अभिजग्मुर्दिशः सर्वा गरुडानिलवेगिनः। ततस्तेषु प्रयातेषु देवसङ्गाः सहर्षिभिः भूतानि च भयं जग्मुस्तेषां पतनशङ्कया। ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पक्षांश्चिच्छेदवज्रेण तत्र सहस्रशः समामुपागतः क्रुद्धो वज्रमुद्यम्य देवराट्। ततोऽहं सहसा क्षिप्तः स्वसनेन महात्मना अस्मिन् लवणतो ये च प्रक्षिप्तः प्लवगोत्तम गुप्तवक्षसमग्रश्च तव पित्राभिरक्षितः। ततोऽहं मानयामि त्वां मन्यो हि मम मारुतः त्वया मे ह्येष सम्बन्धः कपिमुख्यमहागुणः। अस्मिन्नेवं गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमनाः कर्तुं त्वमर्हसि महाकपे। श्रमं मोक्षय पूजां च गृहाण कपिसत्तम प्रीतिं च बहुमन्यस्व प्रीतोऽस्मि तव दर्शनात्। एवमुक्तः कपिश्रेष्ठस्तं नगोत्तममब्रवीत् प्रीतोऽस्मि कृतमातिथ्यं मन्युरेषोपनीयताम्। त्वरते कार्यकालो मे ह्यश्च व्यतिवर्तते प्रतिज्ञा च मया दत्ता न स्थातव्यमिहान्तरे। इत्युक्त्वा पाणिना शैलमालम्ब्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव। स पर्वतसमुद्राभ्यां बहुमानादवेक्षितः पूजितश्चोपपन्नाभिराशीर्भिरनिलात्मजः। अथोध्वं दूरमुत्पत्य हित्वा शैलमहार्णवौ पितुः पन्तानमास्ताय जगाम विमलेऽम्बरे। भूयश्चोर्ध्वगतिं प्राप्य गिरिं तमवलोकयन् वायुसूनुर्निरालम्बे जगाम विमलेऽम्बरे। तद्वितीयं हनुमतो दृष्ट्वा कर्म सुदुष्करं प्रशंसुः सुराः सर्वे सिद्धाश्च परमर्षयः। देवताश्चाभवन् हृष्टास्तत्रस्तास्तस्य कर्मणा काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः। उवाच वचनं श्रीमान् परितोषात् स गद्गदं सुनाभं पर्वतश्रेष्ठं स्वयमेव शचीपतिः। हिरण्यनाभशैलेन्द्र परितुष्टोऽस्मि ते भृशम् अभयं ते प्रयच्छामि तिष्ठ सौम्य यथा सुखं। साह्यं कृतं त्वया सौम्य विक्रान्तस्य हनूमतः क्रमतो योजनशतं निर्भयस्य भये सति। रामस्यैष हितायैव याति दाशरथेर्हरिः सत्क्रियां कुर्वता तस्य तोषितोऽस्मि भृशं त्वया।
ततः प्रहर्षमगमद्विपुलं पर्वतोत्तमः देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुं स वै दत्तवरशैलो बभूवावस्थितस्तदा हनुमांश्च मुहूर्तेन व्यतिचक्रामसागरम् ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः अब्रुवन् सूर्यसंकाशां सुरसां नागमातरम् अयं वातात्मजः श्रीमान् प्लवते सागरोपरि हनुमान्नाम तस्य त्वं मुहूर्तं विघ्नमाचर राक्षसं रूपमास्ताय सुघोरं पर्वतोपमं दंश्राकराळं पिङ्गाक्षं वक्त्रं कृत्वा नभस्समं फलमिच्छामहे ज्ञातुं भूयश्चास्य पराक्रमं त्वं विजेष्यत्युपायेन विषादं वा गमिष्यति एवमुक्ता तु सा देवी दैवतैरभिसत्कृता समुद्रमध्ये सुरसा बिभ्रती राक्षसं वपुः विकृतं विरूपं च सर्वस्य च भयावहं प्लवमानं हनुमन्तमावृत्येदुमुवाचः मम भक्षः प्रदिष्टस्त्वमीश्वरैर्वानरर्षभ अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननम् एवमुक्तः सुरसया प्राञ्जलिर्वानरर्षभः प्रहृष्टवदनः श्रीमानिदं वचनमब्रवीत् रामो दाशरथिर्नाम प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः तस्य सीता हृता भार्या रावणेन यशस्विनी तस्याः सकाशं धूतोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साह्यं विषयवासिनी अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते एवमुक्ता हनुमता सुरसा कामरूपिणी अब्रवीन्नातिवर्तेत कश्चिदेशवरो मम तं प्रयान्तं समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् बलं जिज्ञासमाना वै नागमाता हनूमतः प्रविश्य वदनं मेद्य गन्तव्यं वानरोत्तम वरयेषु पुरा दत्तो मम धात्रेति सत्वरा व्यादाय वक्त्रं विपुलं स्थिता सा मारुतेः पुरः एवमुक्तः सुरसया क्रुद्धो वानरपुङ्गवः अब्रवीत् कुरु वै वक्त्रं येन मां विषहिष्यसे इत्युक्त्वा सुरसां क्रुद्धो दशयोजनमायतः दशयोजनविस्तारो बभूव हनुमांस्तदा तं दृष्ट्वा मेघसंकाशं दशयोजनमायतं चकार सुरसा चास्यं विगुंशद्योजनमायतं तां दृष्ट्वा विस्तृतास्यान्तु वायुपुत्रः सुबुद्धिमान् हनुमांस्तु ततः क्रुद्धस्त्रिगुंशद्योजनमायतः चकार सुरसा वक्त्रं चत्वारिगुंशत्तयोश्रितं बभूव हनुमान् वीरः पञ्चाशद्योजनोश्रितः चकार सुरसा वक्त्रं षष्टियोजनमायतं तथैव हनुमान् वीरः सप्ततिर्योजनोश्रितः चकार सुरसा वक्त्रमशीतियोजनायतं हनुमानचलप्रख्यो नवतियोजनोश्रितः चकार सुरसा वक्त्रं शतयोजनमायतम् तद्दृष्ट्वा व्यादितं चास्यं वायुपुत्रः सुबुद्धिमान् दीर्घजिह्वं सुरसया सुघोरं नरकोपमं स संक्षिप्यात्मनः कायं जीमूत इव मारुतिः तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्ठमात्रकः सोऽभिपत्याशु तद्वक्त्रं निष्पत्य च महाजवः अन्तरिक्षे स्थितः श्रीमानिदं वचनमब्रवीत् प्रविष्टोऽस्मि हि ते वक्त्रं दाक्षायणी नमोऽस्तु ते गमिष्ये यत्र वैदेही सत्यश्चासीद्वरस्तव तं दृष्ट्वा वदनान्मुक्तं चन्द्रं राहुमुखादिव अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् अर्धसिद्धैर्हरिश्रेष्ठ गच्छ सौम्य यथा सुखं समानयस्व वैदेहीं राघवेण महात्मना तद्धृतीयं हनुमतो दृष्ट्वा कर्म सुदुष्करं साधु साध्विति भूतानि प्रशशंसुस्तदा हरिम्
स सागरमनादृश्यम् अभ्येत्य वरुणालयं जगामाकाशमाविश्य वेगेन गरुडोपमः सेविते वारिधाराभिः पतगैश्च निषेविते चरिते कैशिकाचार्यैरैरावतनिषेविते सिंहकुञ्जरशार्दूलपतगोरगवाहनैः विमानैः सम्पतद्भिश्च विमलैः समलङ्कृते वज्राशनिसमाघातैः पावकैरुपशोभिते कृतपुण्यैर्महाभागैः स्वर्गजिद्भिरलङ्कृते वहता हव्यमत्यर्थं सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्कतारागणविभूषिते महर्षिगणगन्धर्वनागयक्षसमाकुले विविक्ते विमले विश्वे विश्वावसुनिषेविते देवराजगजाक्रान्ते चन्द्रसूर्यपते शिवे विताने जीवलोकस्य वितते ब्रह्मनिर्मिते बहुशः सेविते वीरैर्विद्याधरगणैर्वरैः जगामवायुमार्गे तु गरुत्मानिव मारुतिः हनुमान्मेघजालानि प्रकर्षन्मारुतो यथा कालागरुसवर्णानि रक्तपीतसितानि च कपिना कृष्यमणानि महाभ्राणि चकाशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रावृषीन्दुरिवाभाति निष्पतन् प्रविशंस्तदा प्रदृश्यमानः सर्वत्र हनुमान् मारुतात्मजः बेजेऽम्बरं निरालम्भं लम्बपक्ष इवाद्रिराट् प्लवमानं तु तं दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी अद्य दीर्घस्य कालस्य भविष्याम्यहमाश्रिता इदं हि मे महत्सत्त्वं चिरस्य वशमागतम् इति संचिन्त्य मनसा छायामस्य समाक्षिपत् छायायां गृह्यमाणायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पङ्गुकृतपराक्रमः प्रतिलोमेन वातेन महानौरिव सागरे तिर्यगूर्ध्वमदश्चैव वीक्षमाणस्ततः कपिः ददर्श सुमहत्सत्त्वमुक्तितं लवणाम्भसि तद्धृष्ट्वा चिन्तयामास मारुतिर्विकृताननं कपिराजेन कथितं सत्त्वमद्भुतदर्शनं छायाग्राहि महावीर्यं तदिदं नात्र संशयः स तां बुद्ध्वार्थतत्त्वेन सिंहिकां मतिमान् कपिः व्यवर्धत महाकायः प्रावृषीव वलाहकः तस्य साकायमुद्वीक्ष्य वर्धमानं महाकपेः वक्त्रं प्रसारयामास पातालान्तरसन्निभं घनराजीव गर्जन्ति वानरं समभिद्रवत् स ददर्श ततस्तस्या विवृतं सुमहन्मुखं कायमात्रं च मेधावी मर्माणि च महाकपिः स तस्या विवृते वक्त्रे वज्रसंहननः कपिः संक्षिप्य मुहुरात्मानं निपपात महाबलः आस्ये तस्या निमज्जन्तं ददृशुः सिद्धचारणाः गृह्यमानं यथा चन्द्रं पूर्णं पर्वणि राहुणा ततस्तस्या नखैस्तीक्ष्णैर्मर्माण्युत्कृत्य वानरः उत्पपातात वेगेन मनः सम्पातविक्रमः तान्तु दृष्ट्या च धृत्या च दाक्षिण्येन निपात्य च स कपि प्रवरो वेगाद्ववृद्धे पुनरात्मवान् हृतहृत्सा हनुमता पपात विदुराम्भसि स्वयंभुवेन हनुमान् सृष्टस्तस्या विनाशने तां हतां वानरेणाशुपतितां वीक्ष्य सिंहिकां भूतान्याकाशचारीणि तमोचुः प्लवगोत्तमं भीममद्य कृतं कर्म महत्सत्त्वं त्वया हतं साधयार्थम् अभिप्रेतमरिष्टं प्लवतां वर यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्द्राक्ष्यं स कर्मसु न सीदति
स तैः सम्भावितः पूज्यैः प्रतिपन्नप्रयोजनः। जगामाकाशमाविश्य पन्नगाशनवत्कपिः प्राप्तभूयिष्ठपारस्तु सर्वतः प्रतिलोकयन् योजनानां शतस्यान्ते वनराजिं ददर्श सः। ददर्श च पतन्नेव विविधद्रुमभूषितं द्वीपं शाकामृगश्रेष्ठो मलयोपवनानि च सागरं सागरानूपं सागरानूपजान् द्रुमान् सागरस्य च पत्नीनां मुखान्यपि विलोकयन् स महामेघसंकाशं समीक्ष्यात्मानमात्मवान् निरुन्दन्तमिवाकाशं चकार मतिमान्मतिम्। कायवृद्धिं प्रवेगं च मम दृष्ट्वैव राक्षसाः मयि कौतूहलं कुर्युरिति मेने महाकपिः। ततः शरीरं संक्षिप्य तन्महीधरसन्निभं पुनः प्रकृतिमापेदे वीतमोह इवात्मवान्। तद्रूपमतिसंक्षिप्य हनुमान् प्रकृतौ स्थितः त्रीन् क्रमान् इव विक्रम्य बलिवीर्यहरो हरिः। स चारु नानाविधरूपधारी परं समासाद्य समुद्रतीरं परैरशक्यः प्रतिपन्नरूपं समीक्षितात्मा समवेक्षितार्थः। ततः स लम्बस्य गिरेः समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्दालकनारिकेळे महाद्रिकूटप्रतिमो महात्मा। ततस्तु सम्प्राप्य समुद्रतीरं समीक्ष्य लङ्कां गिरिवर्यमूर्ध्निं कपिस्तु तस्मिन् निपपातपर्वते विधूय रूपं व्रजयन् मृगद्विजान्। स सागरं दानवपन्नगायुधं बलेन विक्रम्य महोर्मिमालिनं निपत्य तीरे च महोदधेस्तदा ददर्श लङ्काम् अमरावतीमिव। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे सागरलङ्घनं नाम प्रथमः सर्गः। श्रीमद् सुन्दरकाण्डत्तिन् सागरलङ्घनं एनप्पडुम முதல் सर्गம் முற்றிற்று। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तु जीवन्तु शरदां शतं। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः। यन्मङ्गलं सहस्राक्षे सर्वदेव नमस्कृते वृत्रनाशे समभवत् तत्ते भवतु मङ्गलं। मङ्गलं कौसलेन्द्राय महनीय गुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलं। यन्मङ्गलं सुपर्णस्य विनता कल्पयत् पुरा अमृतं प्रार्थयानस्य तत्ते भवतु मङ्गलम्। अमृतोत्पादने दैत्यानघ्नतो वज्रधरस्य यत् अदितिर्मङ्गलं प्रादात् तत्ते भवतु मङ्गलं। त्रीन् विक्रमान् प्रक्रमतो विष्णोरमिततेजसः यदासीन्मङ्गलं राम तत्ते भवतु मङ्गलं। ऋतवः सागराद्वीपा वेदालोकादिशश्च ते मङ्गलानि महाबाहो दिशन्तु तव सर्वदा। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्री रामचंद्र प्रियताम। कायेन वाचा मनसेन्द्रियर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ओं सर्वं तत्सत् ब्रह्मार्पणमस्तु।